ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः कथपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्दिशीयप्रकरणे भवामः। तत्र प्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। तत्र अस्य प्रकरणस्य प्रथमं सूत्रम् अधिकारसूत्रम् अस्माभिः सर्वादौ पठितं प्राक्दिशो विभक्तिः इति। तत्र दृष्टं यत् दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति यत् सूत्रं वर्तते ततः पूर्वं सूत्रैः ये प्रत्ययाः विधीयन्ते तेषां प्रत्ययानां विभक्तिः इति संज्ञा भवति। तेषां प्रत्ययानां विभक्तिसंज्ञाकरणे तत्र कतिपयप्रयोजनानि ग्रन्थकारेण उक्तान्येव। तानि अनुपदमेव अग्रे अपि अस्माभिः द्रक्ष्यन्ते। न विभक्तौ तु स्मः इत्यादीनि। ततश्च स्वार्थिकाः इतः अग्रे प्रत्ययाः पठनीयाः वर्तन्ते इत्यपि सूचितं ग्रन्थकारेण। समर्थानां प्रथमाद्वा इत्यस्मात् सूत्रात् समर्थानां प्रथमात् इति अनयोः पदयोः अत्र अनुवर्तनं न भवति। वा इति तु अनुवर्तते एव व्याख्यानात्, यतः पक्षे वाक्यमपि अपेक्षितम् अथवा पदान्तरमपि नाम विग्रहवाक्यमपि अपेक्षितं। लौकिकविग्रहवाक्यमपि अपेक्षितं व्यवहारे। ततश्च अस्माभिः किंसर्वनामबहुभ्यो द्व्यादिभ्यः इति अधिकारान्तरं पठितं। किमः सर्वनाम्नः बहुशब्दाच्च इति प्राग्दिशः अधिक्रियते। नाम एते शब्दाः किम् इति शब्दः सर्वनाम गणे पठिताः शब्दाः ते अपि च सर्वनामगणे अपि द्व्यादयः ये सन्ति ते न, तेभ्यः शब्देभ्यः एव अत्र प्रत्ययाः विधास्यन्ते। तत्र अनन्तरम् अग्रे तसिलादिषु प्रत्ययेषु परतः केषाञ्चन सर्वनामशब्दानां स्थाने केचन आदेशाः भविष्यन्ति। तान् आदेशान् आदौ एव ग्रन्थकारः उक्तवान्। तत्र अग्रिमसूत्रे इदमः इष् इति पठितं। नाम इदम् इत्यस्य स्थाने इष् इति आदेशः भवति प्राग्दिशीयः प्रत्ययः यदा परतः भवति तदा। ततः एतेतौ रथोः इति सूत्रं पठितम्। इदं शब्दस्य एत इत् इत्येतौ आदेशौ भवतः यथासङ्ख्यं रेफादौ थकारादौ च प्राग्दिशीये प्रत्यये परे इति तस्य अर्थः अस्माभिः दृष्टः। इदमः इष् इत्यनेन यः इष् इति आदेशः विधीयते तस्य अपि अयम् अपवादः भवति। तदनन्तरम् एतदोन् इति सूत्रम् अस्माभिः पठितम्। अत्र सूत्रे योगविभागः अभीष्टः, अतः योगविभागः कर्तव्यः। तस्मात् सूत्रार्थद्वयम् अत्र लभ्यते। एतदः एतैतौ स्तः रथोः, नाम रेफादिप्रत्यये परतः थकारादिप्रत्यये परतः एतद् इति शब्दस्य स्थाने एत इति आदेशः इत् इति आदेशश्च भवति। ततः द्वितीयं सूत्रमत्र विभक्तम् अन् इति, नाम विभागानन्तरं द्वितीयं यत् सूत्रं लब्धं तत् अन् इति। एतदः इत्येव इति तत्र उक्तं। नाम एतद् इत्यस्य स्थाने अन् इति आदेशः भवति। अयञ्च अन् इति अनेकाल्त्वात् सर्वमग्रस्य एतद् इत्यस्य स्थाने प्रवर्तते। तदनन्तरं न लोपः प्रातिपदिकान्तस्य इत्यनेन तस्य नकारस्य लोपः भवति इति
इदं सूत्रम् अस्माभिः पठितं। तदनन्तरं सर्वशब्दस्य स इति आदेशः विकल्पेन भवति दकारादिः प्रत्ययः यदा परतः भवति इत्येतन्निमित्तम् अस्माभिः नाम एतदादेशविधायकं सूत्रम् अग्रिमम् अस्माभिः पठितं। सर्वस्य सौन्यतरस्यान्ति इति तस्य अर्थः दृष्टः। प्राग्दिशीये दकारादौ प्रत्यये परे सर्वस्य सो वा स्यात् इति एतावन्ति सूत्राणि अस्माभिः दृष्टानि। ततश्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः च इत्थं लक्षिता। दि इति सप्तम्येकवचनं प्राग्दिशीयविशेषणं यस्मिन् विधिस्तदादावल्ग्रहणे इति तदादिविधिः। तदाह प्राग्दिशीये दकारादाविधि सदा इत्युदाहरणं नाम अग्रे वक्ष्यते, परन्तु अत्रैव स्पष्टीकरणं तस्य उदाहरणं नाम स्पष्टीकरणाय तदुदाहरणं व्याख्यात्रा प्रस्तुतं। मूले तु नोक्तं, मूले तु अग्रे एव वक्ष्यते यदा वयं तत्र सर्वैकान्यकिन्यत्तदः कालेता इति सूत्रं पठिष्यामः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अधुना तावत् अग्रिमस्य पाठस्य आरम्भो भवति। इदानीं तद्धितेषु प्राग्दिशीयप्रकरणस्यास्य अस्माकं क्रमे द्वितीयः पाठस्तत्र आरब्धो भवति। तद्धितेषु प्राग्दिशीयप्रकरणम् इत्यस्य तत्र किं कथयति व्याख्याता इति द्रष्टव्यं। कथयति तदेवं तसिलादिप्रत्ययेषु प्राग्दीव्यतीयेषु परेषु कतिपयान् आदेशान् विधाय नाम केचन आदेशाः इदं शब्दस्य स्थाने एतद् शब्दस्य स्थाने सर्वशब्दस्य स्थाने तान् आदेशान् विधाय अथवा उक्त्वा तसिलादिप्रत्ययान् वक्तुम् उपक्रमते इति। अष्टाध्यायी क्रमानुसारेण एव आगच्छन्नस्ति कौमुदीकारः अपि अत्र अस्मिन् प्रकरणे। तद्धितेषु प्रायशः सर्वत्रापि विशेषेण अत्र समीचीनं कथयति तसिलादिप्रत्ययान् वक्तुम् उपक्रमते। नाम तसिलादिप्रत्ययाः स्वार्थे ये भवन्ति ते इदानीं वक्तव्याः, अतः तेषां कथनस्य उपक्रमं करोति अर्थात् आरम्भं करोति इति भावः। तथा हि अग्रे सूत्रं भवति पञ्चम्यास्तसिल् इति। सूत्रे द्वे पदे स्तः, पञ्चम्याः इत्येकं, तसिल् इति चापरम्। पञ्चमी इति पदस्य षष्ठीविभक्तेः एकवचनान्तं पदं भवति पञ्चम्याः इति। तसिल् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति विधीयमानं। प्रकृतसूत्रं प्रति तदेव प्राग्दिशो विभक्तिः इति अस्ति एव। किं सर्वनाम बहुभ्यो द्वयादिभ्यः इति सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्यस्माच्च वा इति अनुवर्तते। समीचीनं। कथयति अग्रे व्याख्याता किमादिभ्य इति मूले पश्यन्तु। पञ्चम्यन्तेभ्यः किमादिभ्यः तसिल् वा स्यात् इत्युक्तम्। किमादयः के? किं सर्वनाम बहुभ्यो द्वयादिभ्यः इत्यत्र ये परिगणिताः किमादयः ते। कथयति किमादिभ्यः अर्थात् किं सर्वनाम बहुभ्यः इत्यर्थः। वा स्यात् इत्युक्तं खलु मूले, वा स्यात्। तर्हि अयं विकल्पार्थः कुतः लभ्यते? तदेव व्याख्याता कथयति समर्थानाम् इत्यतः अर्थात् समर्थानां प्रथमाद्वा इत्यतः वाग्रहणस्य अनुवृत्तेरिति भावः। ततः वाग्रहणं नाम वा इत्यस्य पदस्य अनुवर्तनं भवति। अतः अयं
विकल्पार्थः तत्र लभ्यते। समीचीनम्। तर्हि तत्र रूपाणि नाम उदाहरणानि यानि सन्ति तानि अग्रे वक्ष्यन्ते। ततः पूर्वं तत्र तसिल् प्रत्यये परतः किम् इत्यस्य शब्दस्य स्थाने कश्चन आदेशः भवति। तमादेशविधायकं सूत्रम् अग्रे कथयन् अस्ति। तदिदञ्च सूत्रं सप्तमाध्यायस्य द्वितीयपादस्य भवति। 4,100तमं सूत्रं च इदं भवति। सूत्रम् एवं कुतिहोः इति। तत्र सूत्रे द्वे पदे स्तः। कु इति एकं पदं प्रथमान्तं तद्भवति। तिहोः इति च द्वितीयं पदं। तिश्च हच तिहौ तयोः तिहोः एवञ्च इतरेतरयोगद्वन्द्वसमासः तिहोः इति पदे भवति। समीचीनं। तदेव व्याख्याता कथयति। कु इति लुप्तप्रथमाकं नाम अत्र प्रथमाविभक्तिः वर्तते, तस्याः लोपः जातः वर्तते, सा लुप्ता। अग्रे कथयति किमः कः इत्यस्मात् किमः इत्यनुवर्तते। एवं खलु। अष्टन आविभक्तौ इत्यतः विभक्तौ इति नाम तस्मात् सूत्रात् विभक्तौ इत्यस्य च पदस्य अनुवर्तनं भवति। ततः कथयति तिश्च हच तयोः द्वन्द्वः नाम तिश्च हच तिहौ तयोः तत् तिहोः इति द्वन्द्वः इति अस्माभिः पूर्वम् उक्तमेव। इकारः उच्चारणार्थः नाम ति इत्यत्र यः इकारः वर्तते सः उच्चारणसौकर्यार्थः स्वीकृतः वर्तते। वस्तुतः सः इकारः तत्र अनुबन्धो वा अथवा प्रत्ययावयवो वा इति नास्ति, केवल उच्चारणसौकर्यार्थः केवल। एवं खलु। अग्रे कथयति ताभ्यां विभक्तिर्विशेष्यते नाम त ह इत्याभ्यां विभक्तिः विशेष्यते नाम विभक्तिः अत्र विशेष्यं भवति। त ह इति एतद्द्वयं विशेषणपरकं भवति। ततः तदन्तविधेयं प्रबाध्य तदादिविधिः अत्र प्रवर्तते यस्मिन् विधिस्तदादावल्ग्रहणे। तदेव व्याख्याता कथयति तदादिविधिः तदाह किमः कुः स्यादित्यादिना मूले पश्यन्तु। किमः कुः स्यात् तादौ हकारादौ च विभक्तौ परतः इति। नाम किम् इत्यस्य शब्दस्य स्थाने कु इति आदेशः भवति कदा भवति इति चेत् यदा तादृशः प्रत्ययः परतः भवति यस्य आरम्भे तकारः भवति अथवा हकारः भवति। समीचीनम्। अतः तादृशे प्रत्यये परतः किम् इत्यस्य स्थाने कु इति आदेशः भवति। उदाहरणानि अनुपदमेव वक्ष्यन्ते। कथयति कुत इति कथयति मूले रूपं दत्तं खलु कुतः कस्मात् नाम तसिल् प्रत्ययान्तं रूपं कुतः तद्धितान्तं च कुतः इत्यपि भवति। पक्षे कस्मात् इति तसिल प्रत्ययभिन्नं पदमपि भवति। समीचीनं। तदेव कथयति व्याख्याता किं शब्दात् पञ्चम्यास्तसिल्। एवं खलु। पञ्चम्यास्तसिल् इत्यनेन एव तसिल् प्रत्ययः अत्र भवति। समीचीनम्। अग्रे कथयति सुब्लुक्। एवं खलु। यथा कस्मात् इति लौकिकविग्रहः अत्र भवति, किं नस् इति अलौकिकविग्रहः भवति,
किङ् इत्यवस्थायां पञ्चम्यन्तात् अत्र तसिल् इति प्रत्ययः भवति। तसिलः तस् इति अवशिष्यते। तदनन्तरं सुपोधातुप्रातिपदिकयोः इत्यनेन सुलुक् भवति। एवं खलु, यतः तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति। अतः कथयति किमः कुभावः कुतिहोः इत्यनेन किम् इत्यस्य स्थाने कु इति आदेशो भवति। कु तस् एवं खलु। सस्य ऋत्वविसर्गे सति कुतः, यद्यपि कुतस् इत्यस्मात् सुप्रत्ययः आयाति, तस्य सुप्रत्ययस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। कुतः तदेव कथयति। तसिलादयः प्राक्पाशपः इत्युक्तेः अव्ययत्वम्। एवं खलु। तत्र तद्धितश्च सर्वविभक्तिः इत्यत्र अव्ययप्रकरणे अस्माभिः विस्तरेण पठितं। नाम कीदृशाः ते तत्प्रत्ययाः वर्तन्ते, येषां विधानेन सम्पन्नं पदम् अव्ययम् इत्युच्यते। अतः तत्र परिगणनं कृतं। तसिलादयः प्राक्पाशपः, नाम तसिल् इत्यतः आरभ्य याप्ये पाशप् इति पाशपप्रत्ययः अग्रे यः पठिष्यते, तस्मात् पाशप् इति प्रत्ययात् पूर्वं एते तत्र नाम एतदन्तानां तत्र अव्ययत्वं भवति इति भावः। कथयति वा इत्यनुवृत्तेः फलमाः, नाम समर्थानां प्रथमात् वा इत्येतस्मात् वा इत्यस्यापि अनुवर्तनं भवति खलु। अतः किमर्थं तस्य अनुवर्तनं भवति इति चेत् तस्य प्रयोजनं कथयति। किं कस्मादिति इत्यस्ति खलु अग्रे। कस्मात् नाम पक्षे कस्मात् इत्यपि भवति। तदेव कथयति। तिहोः इत्युक्तेः अत्र न कुभावः इति। तकारे हकारे च प्राग्दिशीये परतः, एवं खलु। किम् इत्यस्य स्थाने कु इति भवति। कस्मात् इत्यत्र तादृशी स्थितिः नास्ति। अत्र तकारादिः हकारादिः वा प्रत्ययः परतः न स्यात्, नास्ति। किञ्च प्राग्दिशीयश्च सः नास्ति। अतः कुभावो न भवति। अतः कस्मात् इत्येव रूपं तत्र भवति। तदिदञ्च रूपम् अस्माभिः हलन्तपुल्लिङ्गनिरूपणावसरे पूर्वं प्रतिपादितं, शब्दाधिकारे पठितं। समीचीनम्। किं शब्दस्य उदाहरणं दत्तम्? अधुना सर्वनाम्नः उदाहरति। यतः द्वितीयः अधिकारः यः पठितः, किं सर्वनाम बहुभ्यो द्व्यादिभ्यः, तद्बुद्धौ स्थापनीयः। तत्र किम् इत्यस्य उदाहरणं प्रस्तुतं, सर्वनाम्नः उदाहरणं च अधुना अत्र प्रस्तूयमानं वर्तते। कथयति तदेव सर्वनाम्नः उदाहरति। यत इति, यतः इति मूलप्रयोगः प्रदत्तः खलु। अतः तत्र कथयति यद् शब्दात् पञ्चम्यन्तात्, यदिति शब्दः पञ्चम्यन्तः यः, तस्मात् सुब्लुक् तसिलः विभक्तित्वात्, नाम का स्थितिः जायते, यद् तस् कथयति तसिलः विभक्तित्वात् तस्मिन् परे तदाद्यत्वं पररूपं। विभक्तिसंज्ञा प्राग्दिशो विभक्तिः इत्यनेन विहितैव अस्ति किल। अतः तसिल् यः विहितः, तसिलः तस् इति अवशिष्यते इति वयं जानीमः। लकारस्य इति संज्ञा इकारोपि न तिष्ठति, तस् इति एव अवशिष्यते। यथा गते उदाहरणे दृष्टं तथा। समीचीनं। कथयति तसिलो विभक्तित्वात् तस्मिन् परे तदाद्यत्वं, नाम तद् इत्यत्र यः अकारः, तस्य अकारस्य स्थाने क्षन्तव्यः, यः दकारः, तस्य दकारस्य स्थाने अकारो भवति। ततः तत्र अतोगुणे इत्यनेन पररूपं भवति। पररूपे च सति तत्र यतस् इति रूपं जायते। सुप्रत्ययः अव्ययादाप्सुपः इत्यनेन तस्य लोपः भवति। सस्य ऋत्वविसर्गे सति यतः इति अव्ययं तत्र सम्पद्यते। कोऽर्थः? यस्मात् इति अर्थः।
पक्षे यस्मात् इत्यपि प्रयोक्तुं शक्नुमः। अग्रे कथयति एवं तच्छब्दात् ततः इति रूपम्। एवं खलु तदिति भवति, तस्मात् तसिल् प्रत्ययः भवति, तसिलः तस् अवशिष्यते। त्यदादिनामः इत्यनेन अत्वं पररूपं तद् अ त तस् ततस् अव्ययत्वात् सोर्लोपः सस्य ऋत्वे विसर्गे सति ततः इति रूपं सिद्धं भवति। अग्रे कथयति पक्षे तस्मात् इति भवति। तदेव यथा पूर्वम् अपि दृष्टं तद्वदत्रापि वाग्रहणसामर्थ्यात् पक्षे तस्मात् इत्यपि प्रयोक्तुं शक्यते इति भावः। तदनन्तरं व्याख्याता इङ्गितं करोति अतः इति। मूले पश्यामः ततः एतदनन्तरम् अतः इति रूपं प्रदत्तं वर्तते। तत्र कथयति एतत् शब्दात् पञ्चम्यन्तात् तसिल् एतदिति शब्दः भवति, अतः तस्मात् तसिल् इति प्रत्ययः भवति। एतद् तस् सुब्लुक् भवति, अर्थात् पञ्चम्याः लुक् भवति। अग्रे कथयति एतदोन् नाम एतदोन् इत्यनेन सूत्रेण एतद् इत्यस्य स्थाने अन् इति सर्वादेशः भवति। का स्थितिः जायते? अन् तस् इत्यवस्थायां न लोपः प्रातिपदिकान्तस्य इत्यनेन अन् इत्यस्य नकारस्य लोपः भवति। ततः नैव अतस् अतस् अव्ययादाप्सुभः इत्यनेन सोर्लोपः सस्य ऋत्वे विसर्गे सति अतः इति च रूपं तत्र सिद्धं भवति। कथयति अग्रे पक्षे एतस्मात् इति भवति। पक्षे एतस्मात् इत्यपि प्रयोगः तत्र भवति इति भावः। अनन्तरं व्याख्याता इतः इति कथयति। मूले इतः इति अग्रिमं रूपं दत्तमस्ति खलु, तत्र इङ्गितं करोति। किञ्च अत्र क्रमशः ये आदेशाः अस्माभिः पूर्वं पठिताः तेऽपि स्मर्तव्याः तत्तद्रूपे। कथयति इदं शब्दात् पञ्चम्यन्तात् तसिल्। इदम् इति शब्दः वर्तते, तस्मात् पञ्चम्यन्तात् तसिल् इति प्रत्ययः भवति। अग्रे कथयति सुब्लुक् पञ्चमी नसीति यः प्रत्ययः वर्तते तस्य लोपः भवति। अग्रे उच्यते इदमः इष्। इदं यः वर्तते तस्य स्थाने च इष् इति आदेशो भवति। अतः तत्र शित्वात् सर्वादेशः भवति। अतः इ तस् इतस् सोर्लोपः सस्य ऋत्वे विसर्गे सति इतः इति रूपं सिद्धं भवति। कथयति पक्षे अस्मात् इति भवति। पक्षे इदं शब्दस्य पञ्चमी विभक्तेः एकवचनम् अस्मात् इत्याख्यं रूपमपि भवत्येव इति भावः। समीचीनम्। अग्रे कथयति अमुतः। मूले पश्यन्तु अमुतः इति रूपं वर्तते। कथयति अदस् शब्दात् पञ्चम्यास्तसिल्। अदस् शब्दः वर्तते, तस्मात् पञ्चम्यन्तात् तसिल् प्रत्ययः भवति। तसिलः तस् इति अवशिष्यते। अदस्तस् इत्यवस्थायां कथयति उत्तमत्वे च। नाम आदौ त्यदादिनामः इति तु भवत्येव। अद अतस् पररूपम् अद तस् उत्तमत्वे च, अर्थात् तत्र अदुसो सेर्दादुदोमः इत्यनेन दकारस्य स्थाने मकारः, दकारोत्तरवर्तिनः अकारस्य च स्थाने उकारः, दकारस्य मकारः अकारस्य उकारः। अतः अमु तस् सुप्रत्ययः आगच्छति, तस्य अव्ययादाप्सुभः इत्यनेन लोपः भवति। अमुतः इति रूपं सिद्धं भवति। कथयति पक्षे अमुष्मात् इति भवति। यतः विकल्पेन वा अयं प्रत्ययः, अतः पक्षे तत्र अमुष्मात् इत्यपि प्रयोक्तुं शक्यम् इति भावः। अग्रे उदाहरणं प्रस्तूयते बहुतः इति। समीचीनम्।
बहुभ्यः अथवा बहोः इति विग्रहः तत्र कर्तव्यः। सम्यक्। अतः बहु इत्यस्मात् शब्दात् तत्र तस् इति प्रत्ययः भवति पञ्चम्यास्तसिल् इत्यनेन एव। अतः बहोः बहुभ्यः इति वा विग्रहः प्रकटनीयः, प्रदर्शनीयः। अतः बहु तस् सुप्रत्ययस्य लोपः सस्य ऋत्वविसर्गे सति बहुतः इति अव्ययं सिद्धं भवति, अथवा इति प्रयोगः सिद्धः भवति। तदेव कथयति व्याख्याता अग्रे, पक्षे बहुभ्यः इति भवति। यस्मिन् पक्षे तस् इति प्रत्ययो न भवति, तसिल् इति प्रत्ययो न भवति, तत्र बहुभ्यः इत्यपि रूपं सिद्धं भवति इति अर्थः। समीचीनम्। अग्रे कथयति, द्व्यादेस्त्विति मूले उक्तं पश्यन्तु। द्व्यादेस्तु द्वाभ्याम् इति, नाम सर्वादिगणे द्व्यादिनां निषेधः खलु उक्तः। तदेव कथयन्नस्ति, सर्वनामत्वात् प्राप्तस्तसिल्। किं सर्वनामं बहुभ्यो द्व्यादिभ्यः इति खलु उच्यते। अतः सर्वनामत्वात् प्राप्तस्तसिल् द्व्यादिपरिदासान् नेत्यर्थः। नाम तत्र द्व्यादिनां परिदासः अर्थात् निषेधः उक्तः, अतः अत्र तसिल् न भवति। अतः अत्र द्वितः इति वक्तुं न शक्यते। अतः अत्र पञ्चम्याः अर्थः यदि विवक्षणीयः तर्हि पञ्चमी विभक्ति एव साक्षात् योजनीयः। अतः द्वाभ्याम् इत्येव तत्र वक्तव्यम् इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति पञ्चम्यास्तसिल् इत्यत्र। समीचीनम्। अग्रे इदानीं सूत्रं वर्तते, अग्रिमं सूत्रं पठामः। तच्च वर्तते एवं, तसेश्च इति। कथयति, परस्य तसेरिति, तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः अस्माभिः। सूत्रे तसेः इति एकं पदं भवति। तदिदं पदं पञ्चमी विभक्तेः एकवचनान्तं भवति, च इति अव्ययपदं भवति। समीचीनम्। अत्र पञ्चम्यास्तसिल् इत्यस्मात् सूत्रात् तसिल् इति अनुवर्तते। समीचीनं। ततश्च किं सर्वनाम बहुभ्यो द्व्यादिभ्यः इति अधिकारस्तु अस्ति एव। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अपि अत्र अनुवर्तन्ते। समीचीनं। तत्र व्याख्याता कथयति, परस्य तसेरिति मूले पश्यन्तु। किं सर्वनाम बहुभ्यः परस्य, नाम एतेभ्यः शब्देभ्यः परतः। कथयति, तसेस्तसिलादेशः स्यात्। एभ्यः यः तसि इति प्रत्ययः विहितः भवति। कः प्रत्ययः? तसि एकः प्रत्ययः, भिन्नः प्रत्ययः, तसिल् इति च अपरः। समीचीनं। तर्हि तत्र तदेव किं सर्वनाम बहुभ्यः परस्य तसेः, नाम तसीति यः प्रत्ययः, तस्य स्थाने तसिलादेशः स्यात्। तस्य स्थाने अपि तसिल् इति आदेशो भवति। यद्यपि तसि इत्यस्यापि तस् इत्येव अवशिष्यते, तसिल् इत्यस्यापि तस् इत्येव अवशिष्यते, भेदो नास्ति। तर्हि कुतः तत्र तसि इत्यस्य स्थाने तसिल् इति आदेशः क्रियते इति जिज्ञासा भवति। तस्याः जिज्ञासायाः समाधानम् अनुपदमेव भविष्यति अचिरेण। व्याख्याता कथयति, प्रतियोगे पञ्चम्यास्तसिः अपादाने च हीयरुहोः। प्रतियोगे
अपादाने च हीयरुहोः इति च पञ्चमाध्यायस्य चतुर्थपादस्य 45 सूत्रं भवति। अग्रे पठनीयमस्ति इदं द्वयं सूत्रमपि अग्रे पठिष्यते। तत्र कथिति व्याख्याता इति वक्ष्यमाणस्य तसेरित्यर्थः इति आभ्याम् अथवा इत्यादिभ्याम् इत्यादिभिः सूत्रैः यः प्रत्ययः विधीयते तसि इति खलु तत्र विशिष्टे कस्मिंश्चित् अर्थे सः प्रत्ययः वक्ष्यते। तस्य तसि इत्यस्य स्थाने तसिल् इति आदेशः भवति वक्तव्यः इति अभिप्रायः नाम इति सूत्रार्थः। तद्मूलेपि स्पष्टमुक्तमेव किं सर्वनाम बहुभ्यः परस्य तसेः तसिलादेशः स्यात् इति उक्तमेव। समीचीनम्। अग्रे कथयति ननु तसेः तसिल् किमर्थमित्याह नाम तसि इत्यस्य स्थाने तसिल् इति प्रत्ययः कुतः भवति तस्य किं वा प्रयोजनं भवति अतः तदर्थम् अग्रे तस्य प्रयोजनं कथयिष्यति ग्रन्थकारः। किं कथयन्नस्ति इति चेत् स्वरार्थं विभक्त्यर्थं च वचनम् इत्युक्तम्। नाम तसि इत्यस्य स्थाने तसिल् इति आदेशः यः कृतः तत्र प्रयोजनद्वयम्। एकं प्रयोजनं तु स्वरः अपेक्षितः। कः स्वरः? व्याख्याता कथयति लित्स्वरार्थम् इत्यर्थः। नाम लित्स्वरः अपेक्षितः। तत्र स च स्वरः तदा एव भवितुमर्हति यदि सः प्रत्ययः लित् भवति। तसेः स्थाने तसिल् इति विहितश्चेत् तर्हि तु सः लित् सम्पद्यते एव। पुनश्च विभक्त्यर्थम् इति उक्तम्। आम्, लित्स्वरः कथं भवति केन भवति इति तु विषयः तत्र लिति इति सूत्रपठनवेलायां षष्ठाध्यायस्य प्रथमपादस्य 87 सूत्रं भवति लिति। तत्सूत्रपठनवेलायां स्पष्टीभविष्यति। ततश्च विभक्त्यर्थम् इत्युक्तं तत्र उक्तं विभक्तिनिमित्तकत्यदाद्यत्वाद्यर्थमित्यर्थः। एवं खलु? नाम इदानीं पश्यन्तु, प्राग्दिशीयानामेव तत्र विभक्तिः इति संज्ञा उक्ता, प्राग्दिशो विभक्तिः इत्यनेन। परन्तु पञ्चम्यास्तसिः अपादाने च हीयरुहोः इति सूत्रं तु इति तसि प्रत्ययविधायकं सूत्रद्वयं तु चतुर्थे पादे अस्ति। वयं तु इतोपि तृतीये एव पादे स्मः। तृतीये एव पादे च तत्र दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यः दिग्देशकालेष्वस्थातिः इति सूत्रं भवति। तत्रापि 27 सूत्रं भवति। एतावतामेव नाम एतावद्भिः सूत्रैः उक्ताः ये प्रत्ययाः तेषामेव विभक्तिसंज्ञा। तर्हि तसि इत्यस्य विभक्तिसंज्ञा नास्ति। तर्हि तसि इत्यस्य स्थाने तसिल् इति आदेशः न क्रियेत। तर्हि तस्मिन् नाम तस्य विभक्तिसंज्ञायाः अभावे सर्वनामशब्दानां तदाद्यत्वादीनि कार्याणि न स्युः। तदर्थं विभक्तिः निमित्तभूता परतः अपेक्षिता भवति इति। अतः तत्र किमुच्यते चेत् विभक्तित्वमपि यस्य सम्पद्येत तदर्थं तसिल् इति आदेशः तसेः स्थाने उच्यते इति कथयति। अन्यथा परत्वात् तसौ कृते नाम यदि परत्वात् तसिलं प्रबाध्य तसि इति प्रत्ययः एव क्रियते तर्हि कथयति तस्य अप्राग्दिशीयत्वात्
नाम सः तसि इति प्रत्ययः यः वर्तते सः प्राग्दिशीयेषु नान्तर्भवति। अतः अप्राग्दिशीयत्वात् विभक्तित्वाभावात्, नाम विभक्तित्वं न भवति, तदाद्यत्वादिकं न स्यात् इत्यर्थः। अपेक्षितस्थलेषु त्यदादिनामः इत्यादयः विधयः न प्रवर्तेरन् येषां कृते विभक्तिः परतः अपेक्षिता भवति। एवं किल? अतः तसि इत्यस्य स्थाने अपि अयं तसिल् इति प्रत्ययः भवति इति। सम्यक्। उदाहरणानि विस्तरेण तु प्रतियोगे पञ्चम्यास्तसिः अपादाने च हीरुहोः इत्यत्र द्रक्ष्यन्ते। समीचीनम्। प्रद्युम्नः वासुदेवतः प्रति इत्यादीनि उदाहरणानि च तत्र वयं द्रक्ष्यामः। अस्तु। आम्, एतावानेव विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रम् अस्माभिः अत्र पठनीयं वर्तते। अग्रिमं च सूत्रं वर्तते एवं पर्यभिभ्यां च इति। सूत्रे द्वे पदे भवतः पर्यभिभ्याम् इत्येकं पदं भवति, च इति च अपरं पदं भवति। तत्र परिश्च अभिश्च पर्यभी इत्येवं विगृह्यते। ताभ्यां पर्यभिभ्याम् इतरेतरयोगद्वन्द्वसमासः भवति प्रथमे पदे। च इति अव्ययपदं भवति इति वयं जानीमः एव। प्रकृते पञ्चम्यास्तसिल् इत्यस्मात् सूत्रात् तसिल् इत्यनुवर्तते। किं सर्वनाम बहुभ्यो द्व्यादिभ्यः इत्यपि अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते अपि अनुवर्तन्ते। समर्थानां प्रथमाद् वा एतस्मात् वा इत्यपि अनुवर्तते। सूत्रार्थः द्रष्टव्यः। तत्र मूले कथयति आभ्यां तसिल् स्यात्, नाम परि अपि च अभि इति आभ्याम् अपि तसिल् इति प्रत्ययो भवति इति। सम्यक्। एतावानेव सूत्रस्य अर्थः। परितः सर्वतः इति इत्यादीनि उदाहरणानि, अभितः उभयतः इत्यादीनि उदाहरणानि अत्र वक्ष्यन्ते। ततः पूर्वं वार्तिकमत्र अस्ति उच्यमानम् एकं। वार्तिकञ्च वर्तते एवं सर्वोभयार्थाभ्यामेव इति। सर्वोभयार्थाभ्याम् इति एकं पदं वर्तते। तत्र नाम परि अपि च अभि इत्यनयोः क्रमशः सर्वार्थः उभयार्थश्च गम्यमानः स्यात्। परि इत्यस्य सर्वार्थः, अभि इत्यस्य च उभयार्थः गम्यमानः भवेत्। तदा एव आभ्यां तसिल् इति प्रत्ययः भवति। एवं रीत्या अर्थः एतेन वार्तिकेन उच्यते। तर्हि परितः इति रूपं साध्यते। कोऽर्थः तस्य? सर्वतः इत्यर्थः। अर्थः उक्तः वर्तते मूले, सर्वतः इत्यर्थः। परिशब्दात् तसिल् प्रत्ययः, तसिलः तस् इति अवशिष्यते। परितस् सुप्रत्ययः अव्ययादाप्सुपः तस्य लोपः सस्य रुद्धविसर्गे सति परितः इति रूपं च सिद्धं भवति। एवमेव अभितः इति। अभि इत्यस्मादपि तस् इति प्रत्ययः भवति, सुप्रत्ययः आयाति। अभितस् सु, तस्यापि अव्ययादाप्सुपः इत्यनेन लोपः भवति। अभितः इति रूपं च तत्र सिद्धं भवति। कोऽर्थः? उभयतः इत्यर्थः। नाम अनयोः एवमर्थः भवति इति वार्तिककृता अस्माकं कृते बोध्यते। सर्वोभयार्थाभ्यामेव इति। समीचीनं। व्याख्याता कथयति परिषिञ्चति अभिषिञ्चति इत्यादौ वाग्रहणात् पक्षेन तसिल्। एवं खलु? परिषिञ्चति, अभिषिञ्चति,
वाग्रहणं कृतं वर्तते क्व समर्थानां प्रथमाद्वा इत्यस्मात् सूत्रात् वा इत्यस्य अनुवर्तनं वर्तते इति कृत्वा तर्हि अत्रापि परि अपि च अभि अस्ति एव खलु। सिञ्चति इति क्रियापदात् पूर्वं षत्वं तत्र जातं भवति। यदि परि अभि इति अस्ति एव तर्हि पक्षे अत्रापि तसिल् इति भवतु। परिषिञ्चति इत्यस्मिन् अर्थे अपि परितः इति रूपं भवतु। अभिषिञ्चति इत्यस्मिन् अर्थे अपि अभितः इति रूपं भवतु। तथा न, तद् अनिष्टं। परिषिञ्चति इत्यस्मिन् अर्थे परितः इति रूपम् अनिष्टम्। अभिषिञ्चति इत्यस्मिन् अर्थे अपि अभितः इति रूपम् अनिष्टम्। एवं खलु। अतः तत्र वार्तिककृता नियमनं क्रियते। भोः सर्वोभयार्थाभ्यामेव आभ्यां पर्यभिभ्यां तसिल् प्रत्ययः अपेक्षितः, न तु अन्यस्मिन् कस्मिंश्चित् अर्थे इति पङ्क्तेः आशयः। समीचीनम्। एतावानेव विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं च सूत्रं भवति एवं सप्तम्यास्त्रल् इति। सप्तम्याः इति एकं पदं भवति। सप्तमी इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति सप्तम्याः इति। त्रल् इति द्वितीयं पदं भवति। तत्र किंसर्वनाम बहुभ्यो ज्यादिभ्यः इति सूत्रमनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतस्माच्च वा इति अनुवर्तते। मूले तु साक्षात् उदाहरणमेव उक्तं। व्याख्यात्रा तावत् सूत्रार्थः उच्यमानः वर्तते। कथयति किमादिभ्यः सप्तम्यन्तेभ्यः अद्यादिभ्यस्त्रल् इत्यर्थः। एवं किल। सूत्रार्थः स्पष्टः एव अस्ति। कथयति कुत्र इत्यादि रूपाणि कुतः इत्यादिवत्, नाम कुत्र इत्यादीनि यानि रूपाणि साधितानि तानि कुतः इतिवत् सिद्ध्यन्ति इति। तर्हि तत्र कुत्र इत्यस्य कस्मिन् एवं विग्रहः कर्तव्यः। यत्र इत्यस्य यस्मिन्, तत्र इत्यस्य तस्मिन्, बहुत्र इत्यस्य तत्र बहुत्र इत्यस्य बहु इति शब्दः प्रकृते पुंसि स्वीकृतश्चेदपि बहौ इति विग्रहः वक्तव्यः स्यात्, अथवा बहुषु, बहुवचने अपि वक्तुं शक्यते, बहुषु। एवं किल। संख्यावाचकश्चेत् तर्हि तु नित्यबहुवचनान्ततया एव व्यवहर्तव्यम्। अस्तु, किं कथयति इत्यादिरूपाणि कुतः इति इत्यादिवत्, नाम तदेव किम् इति शब्दात् त्रल् प्रत्ययः सप्तम्यन्तात् सप्तम्याः लुग् भवति सुपोधातु प्रातिपदिकयोः इत्यनेन। कुतिहोः तकारादिः प्रत्ययः परतः अस्ति, अतः किं शब्दस्य स्थाने कु इति आदेशः भवति। कुत्र सुप्रत्ययः आयाति, तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। एवं यस्मिन् यत्र यद् इति शब्दः भवति। यद् त्र त्यदादिनामः इत्यनेन तकारस्य अकारः भवति। ततश्च पररूपम् अत्र भवति यत्र यत्र, ततः सुप्रत्ययः आयाति, तस्य सुप्रत्ययस्य च अव्ययादात् सुपः इत्यनेन लोपः भवति। तद् त्रल्, अत्रापि यत्र इति वदेव प्रक्रिया भवति। त अत्र तत्र तत्र सु तत्र इति रूपं सिद्धं भवति सोर्लोपे सति। बहुत्र बहु बहु अथवा बहुषु एवं रीत्या विग्रहे कृते बहु इत्यस्मात् शब्दात् त्रल् इति प्रत्ययः भवति। त्रलः त्र अवशिष्यते। बहुत्र सुप्रत्ययः आयाति, तस्य अव्ययादाप्सुपः इत्यनेन लोपे सति बहुत्र इति रूपं सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं वर्तते। व्याख्याता अपि अग्रिमं सूत्रं आरभते।
मूले अपि इदमो हः इति। सूत्रे द्वे पदे स्तः। इदमः इति एकं पदं भवति, पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। हः हः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। प्रकृते सप्तम्यास्त्रल् इत्यस्मात् सप्तम्याः इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। समर्थानां प्रथमाद्वा एतस्मात् वा इत्यपि अनुवर्तते। मूले उक्तं त्रलोपपादः, नाम त्रलं प्रबाध्येदं प्रवर्तते इति भावः। सम्यक् कथयति, व्याख्यातासूत्रार्थं कथयति। इदं शब्दात् सप्तम्यन्तात् ह प्रत्ययः स्यात् इत्यर्थः। इदम् एतस्मात् त्रल् नास्ति, ह प्रत्ययः भवति, अन्यथा इत्र इति अनिष्टं रूपं भवति स्म इदम इष् इति कृते सति। अतः ह प्रत्ययः भवति। मूले कथयति इषादेशः, नाम इदम इष् इत्यनेन सूत्रेण ह प्रत्यये परतः इष् इति आदेशः भवति। षित्वात् सर्वादेशः सः भवति। अतः इ ह इह सुप्रत्ययः भवति, तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति, इह इति रूपं च तत्र सिद्धं भवति। समीचीनं। ततः अग्रे तत्र रूपं भवति, अग्रे तत्र सूत्रं भवति किमोत् इति। सूत्रे द्वे पदे स्तः। किमः इति एकं पदं पञ्चम्यन्तं भवति, अत् इति द्वितीयं पदं भवति, प्रथमान्तं भवति। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येते अनुवर्तन्ते। समर्थानां प्रथमाद् वा एतस्माद् वा इत्यपि अनुवर्तते। तत्र व्याख्याता इङ्गितं करोति अपकृष्यते इति। मूले पश्यन्तु, वाग्रहणम् अपकृष्यते। कथयति वाह चच्छन्दसि इति, वाह चच्छन्दसि इति उत्तरसूत्रादिति शेषः। अग्रिममेव सूत्रं भवति, द्वादशं सूत्रं वर्तते खलु किमोत् इति। अग्रिमं सूत्रं भवति वाह चच्छन्दसि इति। अग्रे यत् सूत्रं वर्तते तस्मात् सूत्रात् वा इत्यस्य अपकर्षणं क्रियते गतसूत्रं प्रति। तत्र कथयति अग्रे अपकर्षे व्याख्यानमेव शरणं, नाम अत्र अस्य अपकर्षे व्याख्यानमेव शरणं भवति इति। ततः सूत्रार्थं कथयति मूले सप्तम्यन्तात् किमोद्वा स्यात् इति पक्षे त्रल्, नाम सप्तम्यन्तात् किम् इत्यस्मात् शब्दात् अत् इति प्रत्ययः। तदेव कथयति व्याख्याता अत् प्रत्यये तकारः इत्। अयम् आदेशो न, अयं प्रत्ययः अत् इति प्रत्ययः। विकल्पेन भवति पक्षे त्रल् इत्यपि प्रत्ययो भवति इति भावः। सम्यक्। कथयति न विभक्तौ इति निषेधस्तु न भवति, नाम न विभक्तौ तु स्मः इति निषेधः अत्र न भवति। कुतः? तवर्गस्य इत्वप्रतिषेधः अतद्धिते इति वार्तिकात्। तत्र वार्तिकमेकमुच्यते भाष्ये, तवर्गस्य इत्वप्रतिषेधः अतद्धिते। तवर्गस्य इत्वस्य प्रतिषेधः वक्तव्यः सत्यं, परन्तु तद्धिते न। तद्धिते तु इत्वं भवत्येव इति, अयं च तद्धितः वर्तते, अतः तकारस्य इति संज्ञा भवत्येव। समीचीनं। तर्हि का स्थितिः आयाता? किम् अत् किम् अ इति स्थितिः वर्तते। पक्षे त्रल् अपि भविष्यति। त्रलः पक्षे यद्यपि रूपं साधितमेव कुत्र इति, अतः पक्षे साध्यमानः वर्तते प्रयोगः। किम् अ इत्यवस्थायां
तत्र किमस्थाने क्वादेशः करिष्यते तदर्थमग्रे अग्रिमं सूत्रम् अत्र उच्यते सप्तमाध्यायस्थं तच्च वर्तते एवं क्वाति। तत्र व्याख्याता कथयति क्व अति इति छेदः। क्व इति लुप्तप्रथमाकं भवति तदेव कथयति। क्व इति लुप्तप्रथमाकं किमः कः इत्यतः किमः इत्यनुवर्तते। नाम प्रकृतसूत्रं प्रति किमः कः इत्यस्मात् किमः इत्यस्य अनुवर्तनं भवति इति तत्र सप्तमाध्याये। समीचीनं। तदाह किमः क्वेति सूत्रार्थं कथयति मूले पश्यन्तु। किमः क्वादेशः स्यात् अति नाम अकारः यदा परतः भवति अस्माकं सविधे सा स्थितिः अस्त्येव तदेव कथयति व्याख्याता अग्रे। किं शब्दात् सप्तम्यन्तात् अत् प्रत्ययः तकारः इत् अर्थात् किम् इति स्थितिः भवति या स्थितिः अस्माभिः पूर्वं प्राप्ता एव अस्ति। अग्रे कथयति किमः क्वादेशः इति भावः। किम् इत्यस्य स्थाने अनेन सूत्रेण क्व इति आदेशः भवति। क्व एवं खलु क्व इति खलु स्थितिः जायते। क्व इत्यवस्थायां यस्य च इत्यनेन सूत्रेण वकारोत्तरवर्ती यः अकारः वर्तते तस्य अकारस्य लोपः भवति। क्व इति रूपं सिद्धं भवति। तदेव नाम सुप्रत्ययः आयाति तस्य अव्ययादाप्सुतः इत्यनेन सूत्रेण लोपे सति क्वाति इति रूपं तत्र सिद्धं भवति। समीचीनम्। पक्षे कुत्र इति अपि रूपं भवति खलु। व्याख्याता कथयति कुत्रे इति कथयति अप्रत्ययाभावपक्षे त्रली कुतिहोः इति कुभावे रूपं नाम कु इति भवति तदा इदं रूपं पक्षे सिद्ध्यति इति भावः। समीचीनम्। अग्रे कथयति केचित्तु किमोत् इत्यत्र उत्तरसूत्राद् वाग्रहणापकर्षे प्रमाणाभावात् प्रलम्बादित्वा नित्य एव अत् प्रत्ययः। उत्तरसूत्रात् प्रकृते वा इति नापकृष्यते तत्र प्रमाणं नास्ति। किञ्च इदं वदन्त्यपि किं कुत्र इति शब्दः वैदिकः एव लौकिकः नास्ति। नागेशस्तु प्रबलतया अत्र खण्डयति कुत्र इति प्रयोगः नास्ति लोके नास्ति वेदे एव अस्ति। लोके तु क्व इत्येव व्यवहर्तव्यं। तदिदं च मया कदाचित् पूर्वमपि मुखात् यदा कुत्र इति शब्दः निर्गतः आसीत् क्वचित् कस्मिंश्चित् पाठे तदा भवतां कृते उक्तमपि आसीत्। अस्मिन् विषये वयं तद्धितेषु विमर्शं करिष्यामः। अतः केचन कथयन्ति वा इति ग्रहणस्य अपकर्षणे मानं नास्ति नाम प्रमाणं नास्ति अतः लोके क्व इत्येव रूपं। वेदे तु वाह च छन्दसि इति वक्ष्यते अग्रे परन्तु केचन अपकर्षयन्ति। यतः कुत्र इति प्रयोगः यद्यपि शिष्टैः लोके न व्यवहृतः दृश्यते वेदे तु अस्ति अथवा वैदिकवाङ्मये स्यात् लौकिकवाङ्मये नास्ति नाम लौकिकसंस्कृते नास्ति। परन्तु कतिपये केचन प्रयोगाः दृश्यन्ते वा कैश्चित् कवीनाम् इति मया भाति अतः एव लोके अयं प्रयोगः प्रसृतः। वस्तुतः वैयाकरणस्तु नायं सिद्धान्तः परन्तु अन्येषां मतं भवति इति कृत्वा अत्र उक्तं। दीक्षितेनापि मूले प्रतिपादितं वर्तते। कदाचित् तेनापि लोके कुत्र इति प्रयोगः दृष्टः स्यात् अतः तस्य प्रतिपादनार्थम् इदमुक्तं। नागेशेन तु खण्डितं। तदेव कथयति नाम उत्तरसूत्राद् वाग्रहणापकर्षे प्रमाणाभावात् प्रलम्बाधित्वा नित्येव प्रत्ययः कुत्र इति तु अपशब्दः इत्येव अपशब्दः एव इत्याहुः। नाम कुत्र इति अपशब्दः नाम लोके तस्य प्रयोगः नास्ति अतः अपशब्दः वेदे तु भवति इति। समीचीनम्। अस्तु तत्र शिष्टप्रयोगः एव प्रमाणं भवति। यदि लोके शिष्टेन केनापि व्यवहृतं तर्हि तस्य सिद्धिः वक्तुं शक्यते।
अस्तु, एतावानेव विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं वयं पठामः अधुना। वाहचच्छन्दसि सूत्रे कानिचन पदानि वर्तन्ते। प्रथमं पदं वर्तते वा, द्वितीयं पदं वर्तते ह, तृतीयं पदं वर्तते च, चतुर्थं पदं वर्तते छन्दसि इति। वा इति अव्ययं भवति, ह इति प्रथमान्तं पदं भवति। प्रथमस्य तत्र प्रथमायाः तत्र लोपः जातः भवति। तदेव कथयति व्याख्याता, ह इति लुप्तप्रथमाकम्। अग्रे कथयति किमः सप्तम्यन्तात् ह प्रत्ययः स्यादित्यर्थः। नाम तदेव नाम प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद् वा इत्यस्मात् वा तद्धिताः एते अधिकाराः अत्रापि भवन्ति। तदेव सूत्रार्थं कथयन्नस्ति व्याख्याता, किमः सप्तम्यन्तात्, नाम किं शब्दः सप्तम्यन्तः तस्मात् ह प्रत्ययः स्यात्, नाम ह इति प्रत्ययो भवति इति कथयति। चादत्रल् च, प्रकृते च ग्रहणसामर्थ्यात् अत् इति प्रत्ययोऽपि भवति, त्रल् इत्यपि प्रत्ययः भवति इति। एवं खलु। अतः त्रिविधानि रूपाणि अत्र अस्माभिः द्रष्टव्यानि वर्तन्ते। अग्रे पश्यन्तु, व्याख्याता किं कथयति तत् पश्यामः। कथयति यद्यपि वैदिकप्रक्रियायाम् इदम् उपन्यसनीयम् एवं किल, तथापि वाग्रहणस्य पूर्वसूत्रे अपकर्षणज्ञानाय तदुपन्यासः। ओहो, तर्हि दीक्षितेन अयं वाग्रहणम् अत्र समर्थ्यमानं वर्तते। नागेशस्तु अत्र प्रायः नाङ्गीकरोति। नाम अत्र वाग्रहणस्य अपकर्षणम् अपि कैश्चित् उच्यमानं वर्तते, अतः अत्रैव इदं वैदिकं सूत्रं पठितम् इति भावः। समीचीनम्। ततश्च उदाहरणं कुह स्थः, तदेव छन्दसः एव उदाहरणं, वैदिकस्य एव इदम् उदाहरणं वर्तते। कस्मिन् इति विग्रहः भवति, किम् इति शब्दात् ह प्रत्ययः भवति। वाहचच्छन्दसि इत्यनेन किं ह, किम् इत्यस्य स्थाने कुतिहोः इत्यनेन कु इति आदेशः। कुह कुह, कोऽर्थः, क्व अथवा कुत्र इत्येव अर्थः। एवं खलु। कुह जग्मथुः इति अन्यदपि उदाहरणं प्रदत्तम्। समीचीनम्। त्रलः पक्षे तु उदाहरणं तत्र उक्तं खलु व्याख्याता, चादत्रल् च। अत्प्रत्ययपक्षे तु क्व इति उदाहरणं भवति एव। क्वाति इत्यनेन किम् इत्यस्य स्थाने क्व इति आदेशः। त्रल् पक्षे तत्र किम् इत्यस्य स्थाने कुतिहोः इत्यनेन कु इति आदेशः। एवं किल। अतः पक्षे क्व कुत्र इति एतत् रूपद्वयमपि सम्भवत्येव। तत्पूर्वं साधितम् इति कृत्वा मूले पुनः नोक्तम् इति भावः। नाम अत्र नूतनः यः विषयः स एव उक्तः इति भावः। समीचीनम्। ततः अग्रे उच्यते, अग्रिमं सूत्रं पठ्यते, द्वितीयाध्यायस्य सूत्रं पठ्यते। एतदस्त्रतसोस्त्रतसौ चानुदात्तौ इत्यस्ति अग्रिमं सूत्रम्। द्वितीयाध्यायस्य चतुर्थपादस्य त्रयस्त्रिंशम् इदं सूत्रं भवति। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र एतदः इति षष्ठ्यन्तं रूपं भवति। षष्ठीविभक्तेः एकवचनान्तं पदं भवति। त्रतसोः इति सप्तम्यन्तं भवति। सप्तमीविभक्तेः द्विवचनान्तं भवति। त्रतसौ इति तृतीयं यत् पदं भवति तत् प्रथमान्तं भवति। प्रथमाविभक्तेः द्विवचनान्तं भवति। च इति अव्ययपदं भवति। अनुदात्तौ इति च प्रथमान्तं भवति। प्रथमाविभक्तेः द्विवचनान्तं भवति। समीचीनम्।
किं किम् अनुवर्तते तत्र व्याख्याता कथयन्नस्ति पश्यामः। इदमोऽन्वादेशे इत्यस्मात् कथं समग्रं सूत्रं तद् इदमोऽन्वादेशे शनुदात्तस्तृतीयादौ तत्सूत्रमस्माभिः शब्दाधिकारे सुष्ठुतया पठितम्। कथयति इत्यस्मात् अन्वादेशे इत्यनुदात्तः इत्यनुवर्तते। अन्वादेशेषनुदात्तः अन्वादेशे अश् अनुदात्तः त्रीणि पदानि अन्वादेशे अश् अनुदात्तः इमानि त्रीणि पदानि अस्मात् सूत्रात् अनुवर्तन्ते इति भावः। तदाह किमाह अग्रे सूत्रार्थं कथयति। किं कथयति अन्वादेशे इत्यादिना एतत् सूत्रार्थं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे अत्र किं किम् अनुवर्तते इत्येव विचारः अस्माभिः कृतः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं क्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागतिशीयप्रकरणस्यास्य अस्माकं क्रमे द्वितीयः एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः अग्रिमं सूत्रमादाय उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।